अष्टाङ्गहृदयसूत्रस्थाने षष्ठोऽध्यायः अन्नस्वरूपविज्ञानीयम् अध्यायः। अथातो अन्नस्वरूपविज्ञानीयम् अध्यायं व्याख्यास्यामः इति स्माहुआत्रयादयो महर्षयः। अथ शूकधान्यवर्गः। रक्तो महान् सकलमस्तूर्णकः शकुनाहृतः सारमुखो दीर्घशूको रोधशूकः सुगन्धिकः पुण्ड्रः पाण्डुः पुण्डरीकः प्रमोदो घोरसारिवो काञ्चनो महिषः शूको दूषकः कुसुमाण्डकः लाङ्गलालोहवालाख्यः कर्दमः शीतभीरुकः पतङ्गास्तपनीयाश्च ये चान्ये शालयः शुभः स्वादुपाकरसः स्निग्धः वृष्याबद्धाल्पवर्चसः कषायानो रसः पथ्या लघवो मूत्रलाहिमः शूकजेषु वरस्तत्र रक्तस्तृष्णात्रिदोषः महास्तमनुकलमस्तं चाप्यनुततः परे यवकाहायनः पांसु बाष्पनैषधकादयः स्वादुष्णागुरवः स्निग्धः पाक्यम्लाः श्लेष्मपित्तलः सृष्टमूत्रपुरीशाश्च पूर्वं च निन्दितः स्निग्धो ग्राहिलघुः स्वादु स्त्रीदोषघ्नः स्थिरो हिमः षष्टिको व्रीहिषु श्रेष्ठो गौरश्चासीत् गौरतः ततः क्रमान् महाव्रीहि कृष्णव्रीहि जतुमुखः कुक्कुटाण्डकलावाख्य पारावतकशूकरः वरकोद्दालकोज्ज्वाल चीनशारददर्दुरः गन्धनः कुरुविन्दाश गुणैरल्पान्तरः स्मृतः स्वादुरम्लविपाकोऽन्यो व्रीहिः पित्तकरो गुरुः बहुमूत्रपुरीशोष्मा त्रिदोषस्त्वेव पाटलः कङ्गुको द्रवनिवार श्यामाकादिः मङ्लघु तृणधान्यं पवनकृल्लेखनं कफपित्तहृत् भग्नसन्धानकृत्तत्र प्रियङ्गुर्भृङ्गणी गुरुः कोरदूषः परङ्ग्राही स्पर्शे शीतो विशापः रुक्षः शीतो गुरुः स्वादुः सरो विड्वातकृत्यवः वृष्यः स्थैर्यकरो मूत्रं मेदः पित्तकफाञ्जयेत् पीनसश्वासकासोरु स्तम्भकण्ठत्वगामयान् न्यूनो यवादनो यवः रुक्षोष्णो वंशजो यवः वृष्यः शीतो गुरुः स्निग्धो जीवनो वातपित्तः सन्धानकारी मधुरो गोधूमः स्थैर्यकृत्सरः पथ्यानन्दिमुखी शीता कषाय मधुरा लघुः इति शूकधान्यवर्गः। अथ शिम्बिधान्यवर्गः। मुद्गाढकी मसूरादि शिम्बिधान्यं विबन्धकृत् कषायं स्वादुसङ्ग्राही कटुपाकं हिमं लघु मेदः श्लेष्मास्रपित्तेषु हितं लेपोपसेकयोः वरोत्रमुद्गोल्पचलः कलायस्त्वतिवातलः राजमासो नीलकरो रुक्षो बहुशकृद्गुरुः उष्णः कुलत्थाः पाकेम्ला शुक्राश्मश्वासपीनसान् कासार्षः कफवातांश्च घ्नन्ति पित्तास्रदः परं निष्पावो वातपित्तास्र स्तन्यमूत्रकरो गुरुः सरो विदाहि दृक्शुक्र कफशोफ विशापः माशः स्निग्धो बलश्लेष्म मलपित्तकरः सरः गुरुष्णो नीलः स्वादुः शुक्रवृद्धिविरेककृत् फलानि माशवद्विद्यात् काकाण्डोलात्मगुप्तयोः उष्णस्त्वच्युहिमः स्पर्शे
केश्यो बल्योस्तिलो गुरुः अल्पमुत्रः कटुः पाके मेधाग्निकफपित्तकृत् स्निग्धोमस्वादु तिक्तोष्णा कफपित्तकरी गुरुः दृक्शुक्रहृत्कटुः पाके तद्वद्बीजं कुसुम्भजम् मासोऽत्र सर्वेषु अवरो यवकः शुकजेषु च नवं धान्यम् अभिष्यन्ति लघु संवत्सरोषितं शीघ्रजन्म तथा सुप्यं निस्तूषं युक्तिर्भर्जितम् इति शिम्बिधान्यवर्गः। अथ कृतान्नवर्गः। मण्डपेया विलेपीनामोदनस्य च लाघवं यथा पूर्वं शिवस्तत्र मण्डो वातानुलोमनः त्रिड्ग्लानि दोषशेषघ्नः पाचनो धातु साम्यकृत् श्रोतो मार्दवकृत् स्वेदी सन्धूक्षयति चानलं क्षुत्तृष्णाग्लानि दौर्बल्य कुक्षिरोगज्वरापहा मलानुलोमनी पथ्या पेयादीपनपाचनी विलेपी ग्राहिणी हृद्या तृष्णाग्निदीपनिहिता व्रणाक्षीरोगसंशुद्ध दुर्बलस्नेहपायिनाम् सुधौतः प्रसृतः स्विन्नो त्यक्तोष्मा चोदनो लघुः यश्चाग्नेयोषधः क्वाथ साधितो भृष्टतण्डुलः विपरीतो गुरुः क्षीर मांसाद्यश्च साधितः इति द्रव्यक्रियायोग मानाद्यैः सर्वमादिशेत् पृङ्घणः प्रीणनो वृष्य चक्षुष्यो व्रणहारसः मोद्गस्तु पथ्यः संशुद्ध व्रणकण्ठाक्षिरोगिणां वातानुलोमनीको लत्थो कुल्मतूनिप्रतूनिजित् तिलपिन्याकविकृतिः शुष्कशाकं विरूढकं शाण्डकीवटकं दृघ्नं दोशलं ग्लपनं गुरु रसाला वृङ्घणी वृष्या स्निग्धा बल्या रुचिप्रदा श्रमाक्षुतत्रुट्क्लमहरं पानकं प्रीणनं गुरु विष्टम्भिमुत्रलं हृद्यं यथा द्रव्यगुणं च तत् लाजास्त्रिच्छत्यतिसार मेहमेदः कफच्छिदः कासपित्तोपशमना लघवो हिमः पृथुकागुरवो बल्यः कफविष्टम्भकारिणः धानाविष्टम्भिनी रुक्षा तर्पणी लेखनी गुरुः सक्तवो लाघवः क्षित्रेत् श्रमनेत्रामय व्रणान् नन्ति सन्तर्पणः पानात् सद्य एव बलप्रदः नोदकान्तरितान्न द्वे न निशायां न केवलान् न भुक्त्वा न द्विजैच्छित्वा सक्तु नद्या न वा बहुन् पिन्याको ग्लपनो रुक्षो विष्टम्भिदृष्टिदूषणः वेसवारो गुरुः स्निग्धो बलोपचयवर्धनः मुद्गदीजास्तु गुरवो यथा द्रव्यगुणानुगः कुकुलकर्परभ्राष्ट कन्द्वङ्गार विपाचितान् एकयोनिं लघून् विद्यात् अपूपानुत्तरोत्तरम् इति कृतान्नवर्गः। अथ मांसवर्गः। हरिणेन कुरङ्गर्क्ष गोकर्णमृगमातृकः शशशम्भरचारुष्क शरभाद्या मृगः स्मृतः लाववार्तिकवर्ती रक्तवर्त्मककुक्कुभः कपिञ्जलोपचक्राख्य चकोर कुरुवाहवः वर्तको वर्तिका चैव तित्तिरिः क्रकरः शिखी ताम्रचूडाख्य बकर गोनर्दगिरिवर्तिकः तथा शारपदेन्द्राभ वरटाद्याश्च विष्किरः जीवञ्जीवकदात्युः भृङ्गाः शुकसारिकः
लट्वा कोकिलहरित कपोत चटकादयः प्रतुदाः भेकगोधाहि श्वाविदाद्याभिलेषयः गोखराश्वतरोष्ट्राश्व द्वीपी सिंहक्षवानरः मार्जारमूषकव्याघ्र वृकबभ्रुतरक्षवः लोपाकजम्बुकशेन चाशवान्तादवासयः शशघ्निभाषकुरर गृध्रोल्लूककुलिङ्गकः धूमिका मधुहा चेति प्रसहा मृगपक्षिणः वराह महिषन्यङ्कुरुरोहितवारणः श्रीमरश्चमरः खड्गो गवयश्च महामृगः हंससारसकादम्ब बककारण्डवप्लवः बलाकोत्क्रोशचक्राव मद्गोक्रोञ्चादयोपचरः मत्स्यारोहितपाठीन कूर्मकुम्भीरकर्कटः शुक्तिशङ्खोद्रशम्भूक शफरीवर्मिचन्द्रिकः चूलुकी नक्रमकर शिशुमारतिमिङ्गिलः राजीचिलीचिमाद्याश्च मांसमित्याहुरष्टधा मृग्यं वैष्किरिकं किञ्च प्रातुदं च बिलेशयम् प्रासहं च महामृग्यम् अपचरं मात्स्यमष्टधा योनिष्वजाविव्यामिश्र गोचरत्वादनिश्चिते आद्यान्त्याजाङ्गलानुपा मध्यो साधारणो स्मृतो तत्र बद्धमलः शीता लघवो जाङ्गलाहितः पित्तोत्तरे वातमध्ये सन्निपाते कफानुगे दीपनः कटुकः पाके ग्राही रुक्षो हिमः शशः ईषद् उष्ण गुरुस्निग्धा वृङ्घणावर्तकादयः तित्तिरिस्तेषु अपि वरो मेधाग्निबलशुक्रकृत् ग्राहिवर्ण्यो नीलोद्रिक्त सन्निपातहरः परम् नातिपथ्यः शिखीपथ्यः श्रोत्रस्वरवयोदृशां तद्वच्च कुक्कुटो वृष्यः ग्राम्यस्तु श्लेष्मलो गुरुः मेधानलकरा हृद्यः क्रकरः सोपचक्रकः गुरुः सलवणः काण कपोतः सर्वदोषकृत् चटकः श्लेष्मलः स्निग्धा वातघ्नः शुक्रलः परम् गुरुष्णस्निग्धमधुरा वर्गाश्चातो यथोत्तरम् मूत्रशुक्रकृतो बल्या वातघ्नः कफपित्तलः शीता महामृगास्तेषु क्रव्यादप्रसहा पुनः लवणानुरसः पाके कटुकामांसवर्धनः जीर्णार्षो ग्रहणी दोष शोषार्तानां परंहितः नातिशीत गुरुस्निग्धं मांसं माजं मदोषलम् शरीरधातु सामान्यात् अनभिषन्दिवृङ्घणम् विपरीतमतो ज्ञेयम् आविकं वृङ्घणं तु तत् शुष्ककाशश्रमात्यग्नि विषमज्वरपीनसान् कार्श्यं केवलवाताश्च गोमांसं सन्नियच्छति उष्णो गरीयान् महिषः स्वप्नदाढ्यवृहत्वकृत् तद्वद्वराह श्रमः रुचिशुक्रबलप्रदः मत्स्यः परङ्कफकरः चिलीचिमस्त्रिदोषकृत् लावरोहितगोधीणः स्वे स्वे वर्गे वरः परम् मांसं सद्यो हतं शुद्धं वयस्तं च भजेत् त्यजेत् मृतं कृशं भृशं मेद्यं व्याधिवारि विषैर्हतम् पुंस्त्रियोः पूर्वपश्चार्धे गुरुणी गर्भिणी गुरुः लघुर्योषिच्चतुष्पात्सु विहङ्गेषु पुनः पुमान् शिरः स्कन्धोरुपृष्ठस्य कट्यः सख्नोश्च गौरवम्
तथामपक्वाशययो यथा पूर्वं विनिर्दिशेत्। शोणितप्रभृतीनां च धातूनामुत्तरोत्तरं मांसाद्गरीयो वृषण मेढ्रवृक्क यकृत्कुदम् इति मांसवर्गः। अथ शाकवर्गः। शाकं पाठषटीसूषा सुनिषण सतीनजं त्रिदोषघ्नं लघुग्राही स राजक्षववास्तुकम् सुनिषणोऽग्निकृतभृश्य तेषु राजक्षवः परं ग्रहण्यर्षो विकारघ्नः वर्चोभेदी तु वास्तुकम् हन्ति दोषत्रयं कुष्ठं वृष्याशोष्णा रसायनी काकमाची सरास्वर्या चाङ्गेर्यं लाग्निदीपनी ग्रहण्यर्षो नीलश्लेष्म हितोष्णाग्राहिणी लघुः पटोलसप्तलारिष्ट सार्गेष्टावल्गुजामृतः वेत्राग्रबृहती वासा कुटिलीतिलपर्णिकः मण्डूकपर्णिकर्कोट कारवेल्लकपर्पटः नाडीकलायगो जीवा वार्ताकं वनतिक्तकं करीरङ्कुलकं नन्दी कुचैलाशकुलादनी कटिल्लं केम्बुकं शीतं सकोशातककर्कशं तिक्तं पाके कटुग्राही वातलं कफपित्तजित् हृद्यं पटोलं कृमिनोत् स्वादुपाकं रुचिप्रदं पित्तलं दीपनं भेदी वातघ्नं बृहति द्वयं वृषं तु वमिकासघ्नं रक्तपित्तहरं परं कारवेल्लं सकटुकं दीपनं कफजित्परं वार्ताकं कटुतिक्तोष्णं मधुरं कफवातजित् सक्षारम् अग्निजननं हृद्यं रुच्यम् अपित्तलं करीरमात्मनाकरं कषायं स्वादुतिक्तकं कोशातकावल्गुजको भेदीनावग्निदीपनो तण्डुलीयो हिमोरुक्षः स्वादुपाकरसो लघुः मदपित्तविषास्रघ्नः मुञ्जातं वातपित्तजित् स्निग्धं शीतं गुरुस्वादु पृङ्घणं शुक्रकृत्परं गुर्वीसरातु पालङ्क्या मदग्नि चाप्युपोदका पालङ्क्यावत्स्मृतश्चञ्चुः स तु सङ्ग्रहणात्मकः विदारी वातपित्तग्निः मुत्रला स्वादुशीतला जीवनी वृङ्घणी कण्ठ्या गुर्वी वृष्या रसायनं चक्षुष्या सर्वदोषघ्नि जीवन्ती मधुरा हिमा कुष्माण्डतुम्बकालिङ्ग कर्कार्वेर्वारुतिण्डिशं तथात्र पूषचीनाक चिर्भट्टं कफवातकृत् भेदिविष्टम्भ्यभिषन्धि स्वादुपाकरसङ्गुरु वल्लीफलानां प्रवरं कुष्माण्डं वातपित्तजित् वस्ति शुद्धिकरं वृष्यं त्रपूसं त्वतिमुत्रलं तुम्बं वृक्षतरङ्ग्राही कालिङ्गीर्वारुचिर्भटं बालं पित्तहरं शीतं विद्यात्पक्वं मतोऽन्यथा शीर्णवृन्तं तु सक्षारं पित्तलं कफवातजित् रोचनं दीपनं हृद्यम् अष्ठिलानाहनु लघु मृणालविसशालूक कुमुदोत्पलकन्दकं नन्दिमाशककेलूट शृङ्गाटककशेरुकं क्रौञ्चादनं कलोड्यं च रुक्षं ग्राही हिमङ्गुरु कलम्बनालिकामाश कुटिञ्जरकुतुम्बकं चिल्लिलट्वाकलोणिका कुरूटकगवेदुकं जीवन्तझुञ्जवेडगज यवशाकसुवर्चलः आलुकानि च सर्वाणि तथा सूप्यानि लक्षणं
स्वादुरुक्षं सलवणं वातश्लेष्माकरं गुरु शीतलं सृष्टविण्मूत्रं प्रायो विष्टम्भ्यजीर्यति स्विन्नं निष्पीडितरसं स्नेहाढ्यं नातिदोषलं लघुपत्रा तु या चिल्ली सा वास्तु कसमामता तरकारी वरुणं स्वादु सतिक्तं कफवातजित् वर्षाभ्यो कालशाकं च सक्षारं कटुतिक्तकं दीपनं भेदनं हन्ति गरशोफकफानिलान् दीपनः कफवातघ्नाश्चिरिबिल्वाङ्कुरः सरः शतावर्यङ्कुरस्तिक्ता वृष्यादोषत्रयापहः रुक्षुवंशकरीरस्तु विदाहि वातपित्तलः पत्तूरोदीपनस्तिक्तः लिहार्षः कफवातजित् कृमिकासकफोत्क्लेदान् कासमर्दो जयेत्सरः रुक्षोष्णमम्लं कौसुम्भं गुरुपित्तकरं सरं गुरुष्णं सार्षपं बद्ध विण्मुत्रं सर्वदोषकृत् यद्बालम् अव्यक्तरसं किञ्चित् क्षारं सतिक्तकं तन्मूलकं दोषहरं लघुसोष्णं नियच्छति गुल्मकासक्षयश्वास व्रणनेत्रगलामयान् स्वराग्निसादोदावर्त पीनसाश्च महत्पुनः रसे पाके च कटुकम् उष्णवीर्यं त्रिदोषकृत् गुर्वभिषन्धि च स्निग्ध सिद्धं तदपि वातजित् वातश्लेष्माहरं शुष्कं सर्वं मामं तु दोषलं कटुष्णो वातकफः पिण्डालुः पित्तवर्धनः कुठेरशिघ्रुसुरस सुमुखासुरिभूस्त्रीणं फणिजार्जकजम्भीर प्रभृति ग्राहिशालनं विदाहि कटुरुक्षोष्णं हृत्यं दीपनरोचनं दृक्शुक्रकृमिहृत्तीक्ष्णं दोषोत्क्लेशकरं लघु हिद्मकासविषश्वास पार्श्वरुक्पुतिगन्धः सूरसः सुमुखो नाति विदाहि गरशोफः आर्द्रिकातिक्तमधुरा मूत्रलाना च पित्तकृत् लशूनो भृशतीक्ष्णोष्णः कटुपाकरसः सरः हृद्यः केशो गुरुवृष्यः स्निग्धो रोचनदीपनः भग्नसन्धानकृद्बल्यो रक्तपित्तप्रदूषणः किलासकुष्ठगुल्माशो मेहकृमिकफानिलान् सहिद्मपीनसश्वास कासान् हन्ति रसायनं पलाण्डुस्तद्गुणन्यूनः श्लेष्मलो नातिपित्तलः कफवातार्षसाङ्पथ्यः स्वेदेभ्यवहृतो तथा तीक्ष्णो गुञ्जनको ग्राही पित्तिनां हितकृन्नसः दीपनः सूरणो रुच्यः कफघ्नो विशदो लघुः विशेषादर्शसाङ्पथ्यः भूकन्दस्त्वतिदोषलः पत्रे पुष्पे फले नाले कन्दे च गुरुताक्रमात् वरासाकेषु जीवन्ति सार्षपङ्क्त्ववरं परम् इति शाकवर्गः। अथ फलवर्गः। द्राक्षाफलोत्तमा वृष्या चक्षुष्या सृष्टमूत्रवीट् स्वादुपाकरसा स्निग्धा सकषाया हिमा गुरुः निहन्त्यनिलपित्तास्र तिक्तास्यत्वमदात्ययान् तृष्णाकाशश्रमश्वास स्वरभेदक्षतक्षयान् उद्रिक्तपित्ताञ्जयति त्रिन्दोषान् स्वादुदाडिमं पित्ताविरोधिनात्युष्णम् अम्लवातकफापहं सर्वं हृद्यं लघुस्निग्धं ग्राहीरोचनदीपनं मोचखर्जूरपनस
नारिकेलपरूषकम् आम्राततालकाश्मर्य राजादानमधुकजम् सौवीरबदराङ्कोल्ल फल्गुश्लेष्मातकोद्भवम् वातामभिषुकाक्षोड मुकुलकनिकोचकम् उरुमाणं प्रियालं च वृङ्घणं गुरुशीतलम् दाहक्षतक्षयहरं रक्तपित्तप्रसादनं स्वादुपाकरसंस्निग्धं विष्टम्भिकफशुक्रकृत् फलं तु पित्तलं तालं सरङ्कास्मर्यजङ्हिमं शङ्कृन्मूत्रविबन्धघ्नं केश्यं मेध्यं रसायनं वातामधुष्णवीर्यं तु कफपित्तकरं सरं परं वातहरं स्निग्धम् अनुष्णं तु प्रियालजं प्रियालमज्जामधुरो वृष्यः पित्तानिलापः कोलमज्जागुणैस्तद्वत्त्रिच्छर्दिः कासजिच्चसः पक्वं सुदुर्जरं विल्वं दोषलं पुतिमारुतं दीपनं कफवातघ्नं बालं ग्राह्युभयं च तत् कपित्थं मामं कण्ठघ्न दोषलं दोषघातितु पक्वं हिद्मावमथुजित् सर्वं ग्राही विशापहं जाम्बवं गुरुविष्टम्भि शीतलं भृशवातलं सङ्ग्राहि मूत्रशकृतोरकण्ठ्यं कफपित्तजित् वातपित्तास्त्रकृद्बालं बद्धास्ति कफपित्तकृत् गुर्वाम्रं वातजित्पक्वं स्वादम्लं कफशुक्रकृत् वृक्षाम्लं ग्राहिरुक्षोष्णं वातश्लेष्महरं लघु शम्या गुरुष्णं केशघ्नं रुक्षं पीलुतु पित्तलं कफवातहरं भेदी प्लिहार्षः कृमिगुल्मनोत् सतिक्तं स्वादु यत्पीलु नात्युष्णं तत्त्रिदोषजित् त्वक्तिक्तकटुका स्निग्धा मातुलुङ्गस्य वातजित् वृङ्घणं मधुरं मांसं वातपित्तहरं गुरु लघु तत्केसरं कास श्वासहिद्मामदात्ययान् आस्य शोषानिलश्लेष्म विबन्धच्छदरोचकान् गुल्मोदरार्षः शूलानि मन्दाग्नित्वं च ताशयेत् भल्लातकस्य त्वं मांसं वृङ्घणं स्वादुशीतलं तदस्थ्यग्निसमं मेद्यं कफवातहरं परं स्वाद्वम्लं शीतमुष्णं च द्विधा पालेवतं गुरु रुच्यमत्यग्निशमनं रुच्यं मधुरमारुकं पक्वमाशु जरां याति नात्युष्ण गुरुदोषलं द्राक्षापरुषकं चार्द्रम् अम्लं पित्तकफप्रदं गुरुष्णवीर्यं वातघ्नं सरं सकरमर्दकं तथाम्लकोलकर्कन्धूलकुचाम्रातकारुकम् एरावतं दन्तशठं सतूदं मृगलिण्डिकं नातिपित्तकरं पक्वं शुष्कं च करमर्दकं दीपनं भेदनं शुष्कम् अम्लिकाकोलयोः फलं तृष्णाश्रमक्लमच्छेदी लघ्विष्टं कफवातयोः फलानामवरं तत्र लकुचं सर्वदोषकृत् हीमानलोष्णदुर्वात व्याललालादिदूषितं जन्तुजुष्टं जले मग्नम् अभूमिजं मनार्तवम् अन्यधान्ययुतं हीन वीर्यं जीर्णतयाति च धान्यं त्यजेत् तथा शाकं रुक्षसिद्धमकोमलम् असञ्जातरसं तद्वत् शुष्कं चान्यत्र मूलकात् प्रायेण फलमप्येवं तथा बिल्ववर्जितं
इति फलवर्गः। अथ औषधवर्गः। विश्यन्ति लवणं सर्वं सूक्ष्मं सृष्टमलं मृदु वातघ्नं पाकितीक्ष्णोष्णं रोचनं कफपित्तकृत् सैन्धवं तत्र सस्वादु दृश्यं हृद्यं त्रिदोषनोत् लघ्वनोष्णं दृशः पथ्यम् अविदह्यग्निदीपनं लघु सौवर्चलं हृद्यं सुगन्ध्युत्कारशोधनं कटुपाकं विबन्धघ्नं दीपनीयं रुचिप्रदम् ऊर्ध्वा अधः कफवातानुलोमनं दीपनं विडं विबन्धानाहविष्टम्भ शूलगौरवनासनं विपाके स्वादु सामुद्रं कुरु श्लेष्म विवर्धनं सतिक्तकटुकक्षारं तीक्ष्णम् उत्क्लेदि चोद्भिदं कृष्णे सौवर्चलगुण लवणे गन्धवर्जितः रोमकः लघुपांसुत्थं सक्षारं श्लेष्मलं गुरु लवणानां प्रयोगे तु सैन्धवादि प्रयोजयेत् गुल्महृद्ग्रहणी पाण्डु प्लीहानाः गलामयान् श्वासाशः कफकासांश्च शमयेद्यवशुकजः क्षारः सर्वश्च परमं तीक्ष्णोष्णः कृमिजिह्लघुः पित्ताश्रिक्दूषणः पाकी छेद्य हृद्यो विदारणः अपथ्यः कटुलावण्यात् शुक्रोजः केशचक्षुषां हिङ्गुवातकफानाः शूलघ्नं पित्तकोपनं कटुपाकरसंरुच्यं दीपनं पाचनं लघु कषाया मधुरापाके रुक्षा विलवणा लघुः दीपनी पाचनी मेध्या वयसः स्थापनी परम् उष्णवीर्या सरायुष्या बुद्धीन्द्रियबलप्रदा कुष्ठवैवर्ण्यवैश्वर्य पुराणविषमज्वरान् शिरोक्षि पाण्डुहृद्रोग कामलाग्रहणी गदान् सशोषशोफातिसार मेदमोहवमीक्रिमान् श्वासकाशप्रसेकार्ष प्लीहानाः गरोदरं विबन्धश्रोतसाङ्गुल्मम् उरुस्तम्भं मरोचकं हरितकीजयेद्व्याधींस्तास्ताश्च कफवातजान् तद्वदामलकं शीतम् अम्लं पित्तकफापहं कटुपाके हिमं केश्यम् अक्षमीषच्च तत्गुणम् इयं रसायनवरा त्रिफलाक्ष्यामयापहा रोपणी त्वक्कदक्लेद मेदो मेह कफास्रजित् स केसरं चतुर्जातं त्वक्पत्रैलं त्रिजातकं पित्तप्रकोपितीक्ष्णोष्णं रुक्षं रोचनदीपनं रसे पाके च कटुकं कफघ्नं मरीचं लघु श्लेष्मला स्वादुशीताद्रा गुर्वी स्निग्धा च पिप्पली सा शुष्का विपरीतातः स्निग्धा वृष्यारसे कटुः स्वादुपाकानिलश्लेष्म श्वासकासापहासरा नाताम्यत्युपयुञ्जीत रसायनविधिं विना नागरं दीपनं वृष्यं ग्राही हृद्यं विबन्धनोत् रुच्यं लघु स्वादुपाकं स्निग्धोष्णं कफवातजित् तद्वतार्त्रकमेतच्च त्रयं त्रिकटुकं जयेत् स्थौल्याग्निसदनं श्वास कासश्लीपदपीनसान् च विकापिप्पलीमूलं मरीचाल्पान्तरं गुणैः चित्रकोऽग्निसमः पाके सोफाशः कृमिकुष्ठः पञ्चकोलकमेतच्च मरीचेन विना स्मृतं
गुल्मप्लीहोदरानाः शूलग्नं दीपनं परं बिल्वकाश्मर्यतर्कारी पाटलाटिन्तुकीर्महत् जयेत् कषायतिक्तोष्णं पञ्चमूलं कफानिलो ह्रस्वं बृहत्यंशुमती द्वयगोक्षूरकैः स्मृतं स्वादुपाकरसंज्ञाति शीतोष्णं सर्वदोषजित् बला पुनर्नवैरण्ड शूर्पपर्णिद्वयेन तु मध्यमं कफवातघ्नं नातिपित्तकरं सरम् अभिरुवीरजीवन्ति जीवकर्षभकैः स्मृतं जीवनाख्यं तु चक्षुषं वृष्यं पित्तानिलापहं त्रिणाख्यं पित्तजित्तर्भ कासेक्षुशरशालिभिः इति औषधवर्गः शूकशिम्बीजपक्वान्न मांसशाकफलौषधैः वर्गितैरन्नलेशोऽयम् उक्तो नित्योपयोगिकः इति श्रीवैद्यपतिसिंहगुप्तसूनो श्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायां सूत्रस्थाने अन्नस्वरूपविज्ञानयो नाम षष्ठोऽध्यायः।